नमो नमः सर्वेभ्यो नमो नमः। गुरुवर्याः अस्माकं तत्र सन्ति। जी नमस्कारः महोदय। महोदय प्रणमामि, नमो नमः, स्वागतं भवतां। हरि ओम। हरि ओम। सर्वेभ्यो नमो नमः। अहं दीपचन्द्रशभः। हरि ओम। जी नमो नमः। श्रूयते महोदय? हाँ नमो नमः। नमो नमः। किं कार्यक्रमस्य प्रारम्भः भवेत् आदेशः वर्तते? आम्, सर्वे सन्ति? हाँ सर्वे छात्राः सम्मिलिताः सन्ति? सम्मिलिताः सन्ति, एवम्। अस्तु, आरम्भः भवेत्। जी अत्र गौरवजी। हाँ प्रारभ्यताम्। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परम वन्दनीयाः अस्मद् गुरुचरणाः विद्यार्थिनश्च अस्मिन् पञ्चदिवसात्मकस्य आभासिक संस्कृतसम्भाषणशिबिरस्य अद्य सम्पूर्तिसत्रे सम्प्राप्तानाम् अतिथिनां गुरुवर्याणां छात्राणां च स्वागतं वन्दनं च अहं करोमि। यथा वयं जानीमः यत् इयं कक्षा अयं वर्गः 6 दिनाङ्कतः प्रचलन् आसीत्। अद्य अस्य वर्गस्य समापनं महोदये क्रियते। अतः अद्य अस्मिन् कार्यक्रमे अस्य सम्पूर्तिसत्रस्य आरम्भं कर्तुम् अहं सरस्वतीं गातुं सीजल भगिनीम् आकारयामि। भवती अत्र आगत्य सरस्वती वन्दनं या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करा देवः सदा वन्दिता सा मां पातु सरस्वती भगवती निहसे सजाड्यापहा शुक्लां ब्रह्म विचारसार परमा माध्यां जगद्व्यापिनी वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहा हस्ते स्फाटिकमालिका विदधते पद्मासने संस्थिता वन्दे तां सरस्वतीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदाम्। बहुशोभनम्। अग्रे एतस्मादनन्तरम् अहं ध्येयमन्त्रस्य कृते प्रवीणम् आकारयामि। आमुखपटले आगत्य भवान् ध्येयमन्त्रं प्रस्तुतु इति। आं महोदय।
पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् अग्रे चलामः। साम्प्रतं कालः अस्ति अस्माकम् अतिथीनां परिचयस्य। अत्र अतिथीनां परिचयं कार्यम् अहं गौरवं भवामि। अत्र अस्मिन् कार्यक्रमे मुख्यातिथिरूपेण सम्प्राप्ताः सन्ति अस्माकं संस्कृतभारत्याः झारखण्डप्रान्तस्य महाभागाः डॉक्टर दीप रामचंद्र कश्यप महाभागाः अत्र राजते महोदयाः झारखण्ड विविध परिषदः स्वागतं कुर्मः। एवञ्च अत्र विशिष्टातिथिरूपेण समागतवन्तः सन्ति राजकीय संस्कृत महाविद्यालयस्य भागलपुरस्य व्याकरणविभागस्य प्राध्यापकाः डॉक्टर अवधेश कुमार शर्मा महोदयाः अत्र समुपस्थिताः सन्ति। महोदयेभ्यः अपि अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनम् अहं च करोमि। अग्रे कार्यकर्तृबान्धवाः भगिन्यश्च अस्मज्ज्येष्ठाः अस्मत्प्रेरकाः रात्रिवर्याः प्रवीण कुमार महाभागाः अत्र विराजन्ते। महोदयेभ्यः अपि अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनं करोमि। गौरव महोदय भवतः ध्वनिः सम्यक् न आगच्छति। हरि ओं महोदय। अस्तु। साम्प्रतं स्वागत गीते अतिथीनां स्वागतं कर्तुम् अहं साधना भगिनीम् आकारयामि। भवती अत्र आमुखपटले आगत्य स्वागतगीतं प्रस्तौतु इति। साधना भगिनी। साधना मन्ये नास्ति तर्हि मुस्कान् साधना अस्ति वा? अस्तु नास्ति अस्तु सीजल विश्राम आकारयामि यत् स्वागतगीतम् अत्र आगत्य भवती प्रस्तौतु। सीजल। प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं भक्तपुष्पैरार्चिरामः श्रीमतामभिनन्दनं प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनम् अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय अतिथिदेवा वयं हृदयं सभाजनपात्रं विधाय प्रीतिकुङ्कुमाक्षतैर्भावै समं तस्मिन् निधाय प्रीतिकुङ्कुमाक्षतैर्भावै समं तस्मिन् निधाय प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं प्रणति भावैर्व्याहराम स्वागतं शुभवन्दनं स्वागतं शुभवन्दनम्।
बहु शोभना इयं प्रकृतिः। अग्रे एतस्माद् अनन्तरम् अस्माकं गुरुचरणाः अत्र समुपस्थिताः सन्ति। अस्माकं संस्कृतभारत्याः प्रान्तोपाध्यायमहाभागाः। अहं तान् महाभागान् निवेदयामि यत् अस्माकं मार्गदर्शनं कुर्वन्तु, तथा च अस्मभ्यं स्वीयानि आशीर्वचनानि यच्छन्तु इति। गौरव जी, नमो नमः गुरुजी। हाँ अंजलि नमो नमः। गुरुजी एक निमेषः, अत्र प्रवीणः वर्तते, प्रवीण महोदयः किमपि वक्तुम् इच्छन्ति किम्? न महोदय। अस्तु अस्तु, तर्हि अग्रे चलामः। महोदय जी जी गुरुदेव। हरि ओम जी। सर्वेभ्यो नमो नमः। एषः अद्य अहं सम्भाषण वर्गस्य समारोह कार्यक्रमे उपस्थितः अस्मि इति मम सौभाग्यम्। अहम् आद्योपान्तं वर्गे न भवितुं शक्नोति एतत् इति मम किञ्चित् व्यस्तता अस्ति। अतः अहं किञ्चित् उक्त्वा गन्तुम् इच्छामि। अद्य अस्मिन् वर्गे प्रायः कति छात्राः सन्ति? प्रायः वर्गे छात्राणां संख्या क्या अस्ति? 25 इदानीं 25 तु छात्राः। 25 अस्ति जी। बहु उत्तमा संख्या अस्ति, उत्तमा संख्या अस्ति। तो भवतः सर्वे धन्याः यत् भवन्तः सर्वे संस्कृतं पठितुं, संस्कृतं ज्ञातुम् उत्सुकाः। संस्कृत विषये महत्त्वविषये अधिकं वक्तुं नास्ति। संस्कृतस्य महत्त्वं किमस्ति अधुना अस्मिन् विषये चर्चा न करणीया। संस्कृतम् अस्माकं जीवनशैली अस्ति। अस्माकं जीवने संस्कृतस्य सर्वत्र प्रभावः दृश्यते। ये जे संस्कृतं पठन्ति ते कदापि अवसादग्रस्तं न भवन्ति। अधुना छात्राः अवसादग्रस्ताः भवन्ति। ये संस्कृतं सम्यक् पठन्ति, यथा गीता इत्यादिकं पठन्ति, कदापि मनसि अवसादः न आगच्छति इति सर्वे जानन्ति। प्रायः अहं पश्यामि ये जनाः अधुना सेवानिवृत्ताः सन्ति, सम्पर्कं कृत्वा वदन्ति संस्कृतं पठितुम् इच्छामि, यतोहि गीता पठितुम् इच्छामि, गीता पठनाय संस्कृतं पठितुम् इच्छा अस्ति इति जनाः प्रायः मया सह सम्पर्कं कुर्वन्ति। तो भवन्तः अन्याः भाग्यशालिनः, यतोहि भवन्तः स्वजीवने संस्कृतस्य महत्त्वं ज्ञात्वा संस्कृतम् अधुना पठन्ति। अधुना भवन्तः 26 छात्राः सन्ति। एकं सूचनां दातुम् इच्छामि अहम्। अस्माकम् अस्मिन् वर्षे भाषाबोधनवर्गः रामगढ़ जनपदे भविष्यति। जून् मासे 2 दिनाङ्कतः सायंकाले तत्र प्राप्तव्यं। 9 दिनाङ्के प्रस्थानमस्ति। तो अत्र ये जे छात्राः सन्ति ते निश्चयेन आगच्छन्तु इति मम आग्रहः अस्ति। तस्मिन् वर्गे भवतां सर्वेषां सम्यक् भाषापरिष्कारः भविष्यति इति अहं चिन्तयामि। भवन्तः सर्वे आगच्छन्तु। अस्य वर्गस्य सूत्रधारः अस्ति रामसेवक मिश्र महोदयः धन्यवादार्हः अस्ति। महोदयः स्वयं दत्त्वा छात्रान् बोधितवान्, छात्राणां ज्ञानवर्धनं कृतवान्। महोदयः बहु उद्यमी अस्ति। महोदयः धन्यवादार्हः अस्ति। अहं चिन्तयामि महोदयः अग्रे अपि अनेन प्रकारेण छात्राणां ज्ञानवर्धनं करिष्यति, संस्कृतभाषायाः विकासः करिष्यति इति अहं चिन्तयामि। पुनः अहं पूर्वमेव उक्तवान् आसं मम समयः अन्यत्र निर्धारितः अस्ति, अतः अहं बहुकालपर्यन्तं वर्गे न भविष्यामि। परन्तु अहम् इच्छामि अस्य वीडियो यदि भवति चेत् भवान् अस्माकं वाट्सप् मध्ये भवान् स्थापयिष्यति, तो अहम् अनन्तरं पश्यामि। भवतः कार्यक्रमस्य रूपरेखाम् एकवारम् अहम् अनन्तरं द्रक्ष्यामि इति मम इच्छा अस्ति। अधुना वर्गे न भविष्यामि इति मम खेदः अस्ति, परन्तु समयः पूर्वनिर्धारितः अस्ति। तो भवतः आग्रहेण अहं पूर्वमेव सूचितवान् कि महोदय अहम् आरम्भे भविष्यामि, पुनः अनन्तरं गमनमस्ति। तो अस्तु, पुनः मिलामः।
पुनर्मेलनं भविष्यति। नमस्कारः सर्वेभ्यो। जी नमस्कारः, सादरं प्रणमामि। अस्य सम्भाषण तत्र सम्पूर्णसमारोहस्य वीडियो निश्चितमेव अहं प्रेषयिष्यामि। अनन्तरम् अहं द्रक्ष्यामि। आगमनार्थं तत्र कोटिकोटिशः तत्र धन्यवादः। एवमेव आशीर्वादान् यदा कदा यच्छन्तु भवन्तः, एवमेव इच्छा वर्तते। छात्राः अस्माकं वर्गे आगच्छेयुः रामगढ़ वर्गे। अहं पुनः सर्वान् अहं सूचयामि। सूचना वर्तते एव। सूचना जी गौरवजी वदतु। अस्तु। अस्माभिः महोदय अत्र अस्माभिः संस्कृतभारत्यां सूचना प्रदत्ता अस्ति, तथापि एकवारं पुनः वदिष्यामः वयं। निश्चयेन एते सर्वे तत्र गमिष्यन्ति। अस्तु, अहं गच्छामि। जी नमो नमः, प्रणमामि। अस्तु महोदय, नमो नमः। नमो नमः महोदय। नमो नमः। धन्यवादाः महोदयाः। महोदयं तु संक्षेपेण सर्वमेव प्रोक्तं। या समस्या अस्माभिः साम्प्रतं दृश्यमाना वर्तते, अवसादः इति डिप्रेशन्, तस्य समाधानमपि अस्माकं संस्कृते एव अस्ति। यः सम्यक् प्रकारेण संस्कृतं पठति सः कदापि अवसादे न गच्छति, डिप्रेशन् मध्ये कदापि न गच्छति इति। अतः धन्यवादाः महोदयाः। अग्रे एतस्मात् अनन्तरम् अस्माकं विशिष्टातिथिरूपेण अत्र समागताः सन्ति डॉक्टर अवधेश कुमार शर्मा महाभागाः। महोदयान् अहं निवेदयामि यत् अस्माकं मार्गदर्शनं कुर्वन्तु, स्वीयानि आशीर्वचनांसि अस्मभ्यं यच्छन्तु इति। महोदयाः। हरि ओम, नमो नमः। जी नमो नमः गुरुदेव, नमो नमः। नमो नमः महोदय। कृष्णाय वासुदेवाय कृष्णाय हरि ओम, नमो नमः। ध्वनि आयाति? आं महोदय, श्रूयते। हरि ओम। आम् श्रूयते। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः, गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मान्याः, अस्य आभासिक संस्कृत संभाषण शिबिरस्य 10 दिवसात्मकस्य समापन समारोहे उपस्थिताः मुख्यातिथिपदेन विराजमानाः प्रान्तीय उपाध्यक्ष महोदयाः डॉक्टर दीपचंद्र राम महोदयाः, अस्य समारोहे अस्मिन् मुख्य वक्तारः डॉक्टर सुबोध साहू महोदयाः, मंच संचालकत्वेन उपस्थिताः श्री गौरव दुबे महोदयाः, प्रशिक्षकाः डॉक्टर रामसेवक मिश्रा महोदयाः अस्माकं मित्राणि सन्ति। अथ च डॉक्टर श्री गौरव दुबे वर्याः, अथ च विशिष्ट प्रशिक्षकाः श्री संदीप महोदयाः, श्री प्रवीण महोदयाः, उपस्थिताः छात्राः, प्रियांश छात्राश्च। आभासीय संस्कृत संभाषण 15 दिवसात्मकस्य संभाषण शिबिरे अहमपि उपस्थितः आसम्, परन्तु कार्यबाधा वशात् कदाचन उपस्थितिः न आसीत्। एतदर्थं क्षमा प्रार्थी अस्मि इदानीं। परन्तु अद्य समयः मया प्राप्तः। मान्याः डॉक्टर रामसेवक मिश्र महोदयाः अत्र आहूतवन्तः, तेन एतदर्थं ते धन्यवादार्हः सन्ति। मान्याः, अत्र छात्रेभ्यः कानिचन उदाहरणानि किञ्चित् दातव्यम् अस्ति। पूर्वमेव मया उक्तम् आसीत्, अद्यापि तदेव वच्मि। यत् वयं सर्वे जानीमः, संस्कृतभाषा
संस्कृतं भाषा अस्माकं सर्वासां भाषाणां जननी इति संस्कृतभाषायाः गौरवं सर्वे जानन्ति। परन्तु अस्य भाषायाः प्रकाण्डविद्वांसः भवन्ति या संस्कृतस्य यदि जानन् अपि तस्य भाषाप्रवाहः न भवति, अर्थात् तस्मिन् कथं वक्तव्यं धाराप्रवाहरूपेण इति चिन्तनीयः। यतोहि संस्कृतं जानामि परन्तु वातावरणे तादृशी स्थितिः नास्ति यस् भाषायाः प्रवाहः भवेत्, अस्माकं सङ्कोचः भवति इति वातावरणनिर्माणम् आवश्यकम् अस्ति। एतदर्थं डॉक्टर रामसेवकमिश्र महोदयेन अहम् आग्रहः कृतवान् आसम् कि महोदय एकहोरापर्यन्तमेव ये छात्राः जिज्ञासवः सन्ति तेभ्यः कृते अवश्यमेव एकहोरात्मकं संस्कृतभाषा आभासीय शिबिरमाध्यमेन छात्रान् प्रबोधयन्तु, येन अस्माकं लाभः भवेत्। एतदर्थं ते सर्वेभ्यः धन्यवादाः सन्ति यत् आभासीयपटले माध्यमेन निरन्तरं ते प्रयासरताः सन्ति। एतदर्थं छात्रेभ्यः अपि धन्यवादः वितरामि। परन्तु समस्या या अस्ति, अस्माकं सर्वेषां कृते एतत् उत्तरदायित्वम् अस्ति यत् भाषायाः प्रवाहः कथं भवेत्। यथा परिवारस्य ये जनाः सन्ति, ग्रामीणाः सन्ति या यत्र कुत्रापि वयं निवसामः तत्रापि संस्कृतस्य प्रचारः, संस्कृतस्य वाचनं भवेत्, तदैव अस्माकं अभ्यासः सम्यक् स्थिरः भविष्यति। यदि अभ्यासः निरन्तरं बाधा भविष्यति तर्हि पुनः पुनः अभ्यासः करणीयः भवति। एतदर्थं छात्रेभ्यः निवेदनम् अस्ति कि ते गच्छन्तु गृहं प्रति, परन्तु अभ्यासः मा विस्मरेत् इति मम आग्रहः अस्ति। इति कृत्वा तेभ्यः सर्वेभ्यः उपस्थितेभ्यो विद्वद्भ्यो नमन् कृत्वा स्वकीयां वाचम् अवसायामि। धन्यवादाः। नमो नमः। नमो नमः। नमो नमः महोदय, धन्यवादाः। सम्यक् एव सत्यमेव अस्ति, अनभ्यासे विसंविद्या। यदि अभ्यासः न भविष्यति तर्हि भाषायाम् अधिकारः न भविष्यति। यदि भाषायाम् अधिकारः भवितव्यः चेत् अभ्यासः आवश्यकः। धन्यवादाः। अग्रे तत्र विशिष्टप्रशिक्षकाः उपस्थिताः सन्ति। आचार्याः श्री संदीप मिश्र महाभागाः, महोदयेभ्यः अपि अस्मिन् कार्यक्रमे स्वागतम् अभिनन्दनं च विदधामि। महोदय संदीप जी, स्वागतं भवतां। कुत्र सन्ति? दर्शनं न भवति। अस्तु। अन्यत् हाँ, नमो नमः। धन्यवादः महोदय। नमो नमः। अस्तु, तावत् अग्रे किमपि चलामः। एतस्मात् अनन्तरम् कथनं वदनाय कः अनुभवः प्राप्तः लब्धः वा इति वदनाय अहं पीयूषम् आकारयामि। अत्र आमुखपटले आगत्य अनुभवं भवता कथ्यताम् इति। पीयूष। आदरणीयाः सर्वेभ्यः नमः। मम नाम पीयूष अस्ति। अद्य अहम् इयं संस्कृतसम्भाषणकक्षायाः विषये स्वानुभवं कथयितुं गच्छामि। इयं कक्षा माम् अतीव अनुपमा, अलौकिकी च अलगत्। विशेषतया संस्कृतभारत्याः शिक्षणपद्धतेः मम मनसि गाढं प्रभावः अभवत्। महोदयानाम् अध्यापनशैली अतीव रोचका आसन्। ते सरलतया हास्येन उदाहरणैः पाठन बोधयितुं
क्षम्यतां बोधयितुं शक्नुमः। एतस्मात् अनन्तरं महोदयानाम् उच्चारणशुद्धतायै विशेषः ध्यानं दत्तवान्, यस्य कारणात् अस्माकं संस्कृत उच्चारणे बहुधा संशोधनम् अभवत्। सर्वातिशयं महत्त्वपूर्णं तु एतत् अस्ति यत् इयं कक्षा माम् अत्र पर्यन्तं नीतवती यत् अद्य अहं संस्कृतेन स्वानुभवं कथयितुं शक्नोमि। साम्प्रतं तु अहं सम्पूर्णतया संस्कृतं वक्तुं न शक्नोमि, किन्तु मम दृढविश्वासः अस्ति यत् मम मस्तिष्के यत् बीजं रोपितं तद् बीजं एकस्मिन् दिवसे विशालवृक्षरूपेण अवश्यमेव विकसितं भविष्यति। एतत् सर्वं विहाय 6 दिनाङ्कतः 20 दिनाङ्कपर्यन्तं संस्कृतभारती इत्यस्य पाठ्यक्रमानुसारं या कक्षा प्रचालिता सा केवलं मम कृते एव न अपि तु अन्येषां कृतेपि वरदानसदृशी सिद्धा इति मम विश्वासः। धन्यवादः। शोभनः अनुभवः आसीत् भवतः। अग्रे चलामः। एतस्मात् अनन्तरम् अहम् एकं गीतं प्रस्तोतुं, सुरावयम् इति गीतं प्रस्तोतुं कोमल भगिनीम् आकारयामि। भगिनी कोमल। आं महोदय, सर्वेभ्यो नमो नमः। सुरावयम् सुरावयम् धीरावयम् वीरावयम् शुतराम् गुणशालिनो बलशालिनो जयगामिनो नितराम् जयगामिनो नितराम् दृढमानसा गत लालसा प्रिय सारसा सततम् जनसेवका अतिभावका शुभचिन्तिका नियतम् शुभचिन्तिका नियतम् धनकामना सुख वासना नच वाचना हृदये ओजस्वला वर्चस्वला अतिनिश्चला विजये अतिनिश्चला विजये गतभीतयो धृत नीतयो दृढ शतयो निखिला यामो वयं समराङ्गणं विजयार्थिनो बाला विजयार्थिनो बाला जगदीश हे परमेश हे सकलेश हे भगवन् जय मङ्गलम् परमोज्ज्वलम् नादेहि परमात्मना नादेहि परमात्मना शूरावयम् धीरावयम् वीरावयम् शुतराम् गुणशालिनो बलशालिनो जयगामिनो नितराम् जयगामिनो
धन्यवाद। बहु शोभना प्रस्तुतिः। अग्रे तस्मादनन्तरम् अहम् अनुभवकथनाय आशीष महोदयं विनिवेदयामि यत् अत्र मुखपटले आगत्य भवता स्व अनुभवः कथ्यताम्। आशीष महोदय। सर्वेभ्यो नमो नमः। मम नाम आशीष कुमार ठाकुर अस्ति। अद्य अस्माकं संस्कृत संभाषणं शिबिरस्य समापनम् अस्ति। अस्मिन् अवसरे अहं गुरुवर्याणां चरणेषु कोटि कोटि प्रणामं करोमि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। मम जीवने गुरुदेवस्य स्थानम् अतीव उच्चं महत्वपूर्णं च अस्ति। मम प्रिय गुरुदेवस्य नाम रामसेवक महोदयः अस्ति। सः एकः आदर्श शिक्षकः श्रेष्ठ मार्गदर्शकः च अस्ति। तस्य सम्पूर्ण जीवनम् अस्माकं कृते प्रेरणादायकम् अस्ति। तस्य पठन शैली अतीव सरला सुबोधा रोचका च अस्ति। येन सर्वे छात्राः अतिशीघ्रम् अवगच्छन्ति। सः अस्मान् सर्वदा स्नेहपूर्वकम् अति धैर्येण च पाठयति। अद्य एषः वर्गः समाप्तः भवति तथापि वयं प्रतिदिनं संस्कृतस्य अभ्यासं करिष्यामः। वयं संस्कृतं न विस्मरिष्यामः। एतादृशं श्रेष्ठं कर्तव्यनिष्ठं च गुरुं प्राप्य अहं धन्यम् अस्मि। अहं मम गुरुदेवं सदा श्रद्धापूर्वकं नमामि। तस्य आदरं च करोमि। अस्मान् संस्कृत शिक्षितुम् अस्माकं मार्गदर्शनं कर्तुं च अहं रामसेवक महोदयस्य गौरव महोदयस्य प्रवीण महोदयस्य संदीप महोदयस्य मनीष महोदयस्य तथा संस्कृत भारती हजारीबाग संस्थायाः सौहृदेन धन्यवादं करोमि। ईश्वरः भवन्तः सर्वान् दीर्घायुष् उत्तम स्वास्थ्य युक्तान् च करोतु इति मम प्रार्थना अस्ति। जयतु संस्कृतं जयतु भारतं। धन्यवादः। सर्वेभ्यो नमो नमः। आम् शोभनं महोदय। कर्तव्यं भवतः बहु शोभनमस्ति। संस्कृतं न विस्मरेयम इति निश्चयः। अस्मादनन्तरं वयम् अग्रे चलामः। कार्यक्रमस्य अस्मिन्नेव क्रमे अहम् एकं गीतं प्रस्तोतुम् अञ्जलि भगिनी। महोदय आम् आं भ्राता अद्य मम गृहे कार्यक्रमः अस्ति तर्हि सर्वप्रथमम् अहम् एकं गीतं प्रस्तौमि। आम् भवत्याः एव अहं नाम इदानीम् उक्तवान्। प्रस्तोतु। आं महोदय। तिष्ठन् महोदय। रामाष्टकम् रामचन्द्राय जनक राजदामनोहराय मामकाभीष्टदाय महित मंगलम। धरी जा रही है। हाँ आम् आम् आगच्छति गायतु। रामचन्द्राय जनक राजदामनोहराय मामकाभीष्टदाय महित मंगलम। कौसलेशाय मन्दहासदाशकोशराय वासवाद विनुद सद्वराय मंगलम।
कोसलेशाय मन्दहासदास कोसलाय वासवादि विनुत सद्वराय मङ्गलम् चार कुङ्कुमोपेत चन्दनादि चर्चिताय हार कचक शोभिताय भूरि मङ्गलम् चार कुङ्कुमोपेत चन्दनादि चर्चिताय हार कचक शोभिताय भूरि मङ्गलम् ललित रत्न कुंडलाय तुलसी वनमालिकाय जलद सदृश देहाय चारु मंगलम् देवकी सुपुत्राय देवदेवोत्तमाय भावगुरु देवकी सुपुत्राय देवदेवोत्तमाय भावगुरुवराय भव्यमङ्गलम् पुण्डरीकाक्षाय फूलचन्द्राननाय अण्डजातवाहनाय अतुलमङ्गलम् पुण्डरीकाक्षाय फूलचन्द्राननाय अण्डजातवाहनाय अतुलमङ्गलम् विमलरूपाय विविधवेदान्तवेद्याय सुमुख चित्त कामिताय शुभ्रमङ्गलम् विमल रूपाय विविध वेदांत वेद्याय सुमुख चित्र कामिताय शुभ्रमङ्गलम् रामचन्द्राय जनक राम मनोहराय मामकाभीष्टदाय महितमङ्गलम् रामदासाय मृदुल हृदय कमलवासदाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् रामदासाय मृदुल हृदय कमलवासाय स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम् स्वामी भद्रगिरिवराय सर्वमङ्गलम्। धन्यवाद महोदय। बहु शोभनम् गीतम् आसीत् भगिनी। कार्यक्रमस्य अस्यामेव श्रृङ्खलायां वयम् अग्रे प्रविशामः। एकं गीतं प्रस्तुतुमहं कनिका आर्याम् आह्वयामि। सा अत्र आगत्य गीतं प्रस्तौतु। कनिका आर्या। नास्ति मन्ये? नास्ति। अस्तु, अग्रे चलामः। साम्प्रतं यस्य अद्य इदानीं साम्प्रतं न नाम उच्चारितम्, एतादृशः यदि कश्चन अस्ति तत्र प्रतिभां प्रस्तौतु स्वकीयां, तादृशः कश्चन अस्ति तर्हि स्वयमेव वदतु। लक्ष्मी किमपि वदेत्? गौरवजी। आम्। अस्माकम् अत्र प्रतिदिनं येषां छात्राणाम् उपस्थितिः आसीत् कक्षायाम्, आम्, तत्र तासु एका बालिका लक्ष्मी, बहवः सन्ति अत्र, लक्ष्मी, लकी, गुंजन, ज्ञान विकास, प्रवीण, माही पांडे, साक्षी, साधना। तर्हि अहम् इच्छामि लक्ष्मी किमपि वदेत् संस्कृतसम्भाषणशिबिरस्य विषये। अनन्तरं लकी अपि किमपि वाक्यद्वयं, साधना अपि वाक्यद्वयम्, एवं द्वयं पञ्चवाक्यं वा। अनन्तरं प्रवीण महोदयं शृणुमः, सन्दीप महोदयं शृणुमः।
आं महोदय सूत्रम् यत्किमपि लक्ष्मी अस्ति अस्तु तर्हि भवान् नामोच्चारणं करोतु गौरव महोदय यदि प्रवीण भवान् किमपि वदतु आं महोदय अस्यां कक्षायाम् अन्तर्जालकक्षायाम् अहं बहु लाभं प्राप्तवान्। पूर्वम् अहं कोऽपि संस्कृतं वाक्यं वक्तुं न शक्नोमि स्म, किन्तु इदानीम् अहं इदानीं पूर्वस्मात् सम्यक् वदामि, अवगच्छामि च। महोदया अपि बहु सम्यक् पाठयन्ति। अभवत् महोदय, इदानीमेव एतावदेव विरमामि। सम्यक्। अस्तु अग्रे साधना किमपि वदतु। वदेत् अथवा गायेत् किमपि, यदि गीतं वर्तते तदपि सम्यक्। संस्कृतगीतं वर्तते, लकी वर्तते, लकी किमपि वक्तुम् इच्छति किम्? लकी महोदय हाँ वदतु। हम संस्कृत बिल्कुल नहीं जानते हैं महोदय। अहं गीतं गायामि किम्? हाँ हाँ सा नवीना अस्ति महोदय, नूतना अस्ति। हाँ सा तु नूतना वर्तते सा। हाँ द्विदिनात् एव आगच्छन्ती अस्ति सा। निश्चितं निश्चितं। हाँ अग्रिमे कार्यक्रमे सा गास्यति। पीयूषः। आं महोदय। भवान् गातुम् इच्छति गीतं? गीतं तु अहं न गातुं शक्नोमि महोदय, स्वरः एव सम्यक् नास्ति। अस्तु तर्हि नास्ति। गौरव महोदय अग्रे साधयतु। आम् अग्रे चलामः। जी अग्रे वयं चलामः। अत्र विशिष्टप्रशिक्षकाः अस्माकं मध्ये सन्ति। अस्माकं प्रथमज्येष्ठाः आचार्य सन्दीप महाभागाः। अहं महोदयान् विनिवेदयामि यत् स्वीयानि आशीर्वचांसि अस्मभ्यं भवद्भिः प्रदीयन्ताम्, अस्माकं मार्गदर्शनं दीयताम् इति। धन्यवादाः। मम ध्वनिः गच्छति? जी आगच्छति। आं महोदय। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तां वन्दे गुरु परंपरां, वन्दे गुरु परंपराम्। एषः आभासीयः मञ्चः। अहं चिन्तयामि आत्मानं धन्यं मनुते, यतोहि स्वस्वक्षेत्रे कृतभूरि परिश्रमाः महान्तः विद्वांसः जनाः अत्र समुपस्थिताः सन्ति। अपार हर्षस्य विषयोऽयं यत् अस्माकम् एषः प्रकल्पः, तथा च विशेषेण रामसेवक महोदयस्य तथा च गौरवस्य प्रयासः बहु उत्तमः, यतोहि एतस्य सीमा निरन्तरं वर्धमाना अस्ति। पश्यतु, अस्माकम् एषः वर्गः केवलं नगरे एव आरम्भः जातः, अनन्तरम् एतस्य कार्यक्षेत्रं जनपदं प्रति गतम्,
अनन्तरं राज्यं प्रति इदानीं अन्यराज्ये अपि नाम अपरस्य ये अन्यत्र ये स्थिताः सन्ति ते अपि अत्र आगत्य लाभान्विताः सन्ति। एतद् नाम एतद् वास्तविकं रूपम् अस्ति। यथा वयं वदामः माता भूमिः पुत्रो अहं पृथिव्या तथा च वसुधैव कुटुम्बकम्। अत्र नाम व्यावहारिक रूपेण दृश्यते। अनन्तरं इदानीं वयं श्रीमत् अवधेश महोदयानां सन्निधौ उपविष्टाः स्मः। अतः वयमपि धन्याः, यतोहि एते जनाः एते इदानीं साक्षात् दरभंगा विश्वविद्यालये व्याकरण विभागे समुपस्थिताः सन्ति। सः विभागः व्याकरण विभागः बहु सुदृढः समृद्धश्च। अहमपि वारद्वयं तत्र गतवान् अस्मि, बहु सम्यक्। इदानीं वयम् एतं वर्गं प्रति किञ्चित् आगच्छामः। नाम संस्कृतं किमर्थं जनाः संस्कृतं पठन्ति, क्यों पठे? तर्हि यदि एतस्य प्रश्नस्य उत्तरं यदि वयम् अन्वेषणं कुर्मः तदा ज्ञायते ज्ञानरूपी नाम यत् भवनं तस्य भवनस्य उपरि तस्य भवनस्य अग्रिमे भागे द्वारं भवति। द्वारस्य उपरि एकः तालः स्थापितः। तस्य तालस्य कुञ्चिका संस्कृतम्। यदि वयं संस्कृतम् अवगच्छामः तर्हि तस्य ज्ञानरूपी भवनस्य अन्ते प्रवेष्टुं वयं योग्याः भवामः। अनन्तरं मनसि आगच्छति संस्कृतं सरलं वा कठिनं वा? संस्कृतं सरलमपि अस्ति कठिनमपि अस्ति। यथा अस्माकं रुचिः तथा वयं प्रयोगं कुर्मः। यदि सामान्य प्रयोगे सामान्य भाषायां वदामः तर्हि संस्कृतं बहु सरलम्। यतोहि अपरा अन्याः ये भाषाः सन्ति ते स्वकीयां भाषां सरलं कर्तुं सरलीकर्तुं च प्रयासरताः सन्ति। तदर्थम् अन्यासां भाषाणाम् आश्रयं स्वीकुर्वन्ति। परञ्च संस्कृते सा व्यवस्था पूर्वतः वयं पठितवन्तः अपि। एकस्य कवेः वचनं शुष्कः वृक्षः अग्रे तिष्ठति इति सरलम्। निरसतरुवर विलसति अग्रे इति कठिनं। तर्हि यथा वयम् इच्छामः तथा प्रयोगं कर्तुं शक्नुमः। इत्यत्र विकल्पाः सन्ति। विकल्पानां संख्या अत्र अधिका। अतः एषा भाषा संस्कृत भाषा सुदृढ़ा समृद्धा च। बहु उत्तमः एषः प्रयासः। अग्रे अपि एषः प्रयासः सर्वदा भवतु। तदर्थम् अहं वाग्देवीं प्रार्थयामि इति एव उक्त्वा अहं विरमामि। धन्यवादः महोदय। अग्रे अयं कार्यक्रमः स्वस्य समापने अन्तिमे चरणे अस्ति। अस्मत् ज्येष्ठ भ्रातृवर्याः विशिष्ट प्रशिक्षकाः प्रवीण कुमार महोदयाः तत्र सन्ति। महोदयान् अहं विनिवेदयामि यद् स्वीयानि आशीर्वचनांसि अस्मभ्यं यच्छन्तु, अस्माकं ज्ञानवर्धनं कुर्वन्तु इति। प्रवीण महोदयाः अस्माकं ज्येष्ठ भ्रातृवर्याः। प्रवीण महोदयाः, हाँ स्वागतं स्वागतं, नमो नमः जी। नमो नमः सर्वे।
अस्माकं यः वर्गः प्रारम्भम् अभवत्, अद्य तु समापन समारोहः अस्ति। महोदयः बहु समयं दत्तवान्। छात्राः अपि बहु लाभं स्वीकृतवन्तः। छात्रान् अपि धन्यवादं ददामि अहं। संस्कृतं सरलं परञ्च वयं चिन्तयामः यत् एतद् बहु क्लिष्टम् अस्ति। तद् वयं न चिन्तित्वा केवलं सरलं चिन्तयामः। यथा लौकिकं यत् संस्कृतम् अस्ति तद् अनुरूपं वयं किमपि वदामः, किमपि कुर्मः चेत् वयं शीघ्रमेव वक्तुं शक्नुमः। यत् वैदिकं चिन्तयामः चेत् काठिन्यमस्ति तद्। तर्हि लौकिकं संस्कृतं यत् वयं हिन्दी माध्यमेन प्रयोगं कुर्मः, यत् किमपि सरलतया तद् अनुरूपम्। इतोपि प्रतिदिनं यदि संस्कृतं वदामः तस्य उपयोगं कुर्मः, वक्तुं प्रयासं कुर्मः चेत् अस्माकं इतोपि संस्कृतस्य वर्धनं भविष्यति। अस्मिन् समाजे यत् किमपि भवति, यथा इदानीमस्ति त्रिभाषासूत्रम् अस्ति, तत्रापि संस्कृतम् अनिवार्यं चिन्तयन्तु। यत्र कुत्रापि गच्छन्ति तत्र भाषात्रयं पठनीयं भवति। तत्र वैकल्पिकी व्यवस्था आसीत् CBSE मध्ये, इदानीं न अस्ति। तर्हि अस्माकं कृते बहु सौभाग्यमस्ति यत् वयमपि संस्कृतं पाठयितुं सर्वत्र स्मः। तर्हि अस्माकमपि किमपि प्रोत्साहनं भविष्यति। तद् कृते संस्कृतम् अनिवार्यं। किमपि करोतु। इदानीं चलति यत् कापि समस्या भवति, यथा भाषणे लेखने, तत्र संस्कृतं भवति। इदानीं यत् संस्कृतं पठति चेत् संस्कृतेन लेखनं, संस्कृतेन भाषणं, प्रश्नम् इत्यादिकं सर्वं संस्कृतेन एव कुर्वन्ति। तर्हि इदानीं भवन्तः संस्कृतं पठन्ति चेत् शोभनमस्ति, बहु शोभनं। वयमपि यदा अवसरम् अमिलत् तदा वयमपि पठितवन्तः। इदानीं छात्राः पठन्तः सन्ति। छात्रायाः कृते अपि सुलभमस्ति। महोदयः पाठितवान्। अत्र यत् किञ्चित् विकासः अभवत्, यावत् अभवत् तावत् सम्यक्। इतोपि एतस्य वर्धनं कर्तुं रामगृहे शिबिरमस्ति, तत्र गच्छन्तु। इतोपि संस्कृतस्य वर्धनं कुर्वन्तु, वक्तुम् इतोपि प्रबुद्धाः भवन्तु इति आग्रहः अस्ति। अन्यत् सर्वं तु जातमेव, महोदयेन उक्तं, बहु सम्यक् रूपेण उक्तं। मम अपि इच्छा अस्ति यत् भवन्तः छात्राः निश्चयेन संस्कृतं पठित्वा संस्कृतं वदन्तु, इतोपि तस्य प्रचारं प्रसारं कुर्वन्तु, अनन्तरं पाठनम् अपि प्रारम्भं कुर्वन्तु। धन्यवादः। बहु धन्यवादः प्रवीण जी, गौरव जी। अत्र अस्माकं तत्र डॉक्टर सुबोध साहू गुरुवर्याणाम् आगमनं जातमस्ति। भवताम् अस्मिन् कार्यक्रमे सादरं स्वागतम् अभिनन्दनं च व्याहरामि। गुरुदेव, गौरव जी। अत्र अस्माकं कार्यक्रमे मुख्य वक्तृरूपेण समागताः सन्ति महोदयाः। येषाम् अहं साक्षात् कृपापात्रः शिष्यः अस्मि। तादृशाः अस्मद्गुरुचरणाः सन्तकुलम्बा महाविद्यालयस्य संस्कृतविभागस्य विभागाध्यक्षः डॉक्टर सुबोध कुमार साहू महाभागः महोदयेभ्यः अस्मिन् कार्यक्रमे अहं स्वागतम् अभिनन्दनं च विदधामि। तथा च महोदयान् निवेदयामि यत् अस्माकं मार्गदर्शनं कुर्वन्तु, तथा च अस्मभ्यं स्वीयानि आशीर्वचनांसि यच्छन्तु महोदयाः। गौरवजी पुनः एकवारं वदन्तु। मन्ये तत्र गुरुमहोदयेन न श्रुतं। हाँ, मम ध्वनि आगच्छति तत्र? जी जी आगच्छति। आं साम्प्रतं सर्वेभ्यो शुभ संध्या।
वयं जानीमः यत् संस्कृतभाषा अस्माकं सर्वासां भाषाणां जननी अस्ति। सर्वा भाषाः संस्कृतभाषायाः एव उद्भूताः, किन्तु इदानीं संस्कृतभाषायाः प्रयोगं सर्वे तावत् न कुर्वन्ति यावत् प्राचीनकाले भवति स्म। तस्य कारणम् अस्ति अन्येषां भाषाणां विकासः। संस्कृतभाषायाः विषये तादृशं चिन्तनं न अभवत् मध्यकाले। मुगलानाम् आक्रमणं, मैक्स् मुलरः या शिक्षापद्धति दत्तवान् सः अपि, किन्तु इदानीमपि संस्कृतभाषायाः महत्त्वम् अस्ति एव। किमस्ति? NEP नेशनल एजुकेशन पॉलिसी अर्थात राष्ट्रीय शिक्षा नीति या नवीना राष्ट्रीय शिक्षा नीति आगता, तस्यां मध्ये परम्परागत ज्ञानस्य विषये अधिकम् अन्वेषणस्य आवश्यकता अस्ति। भारतीय ज्ञान परंपरायां ये ज्ञानम् अस्ति, याः विद्याः सन्ति, तेषां सर्वासां विद्यानाम् इदानीम् अन्वेषणं भवति। संस्कृत भाषायामेव प्राचीन विद्यायाः प्राचीन ज्ञानस्य ग्रन्थं प्राप्यते। अतएव ये संस्कृत छात्राः सन्ति, तेषां कृते एकम् अन्यं कार्यम् आगतं यत् ते संस्कृतस्य अध्ययनं कृत्वा सम्यक् रूपे तस्य ज्ञानं प्राप्य तस्य अन्वेषणं कृत्वा समाजे प्रसारयन्तु इति। अतएव इदानीं संस्कृत छात्राणां कार्यम् अधिकम् अस्ति। अतएव सर्वे विद्यार्थिनः, सर्वे छात्राः, सर्वे शिक्षकाः विचारयन्तु इति यत् मम किं योगदानम् अस्ति। इदानीं नूतन शिक्षा पद्धत्याम् अहं किं दत्तवान्, मया किं देयं, केन प्रकारेण देयं, मया किं ज्ञातव्यं, मया किं पठातव्यम्। यदि सर्वे छात्राः येन प्रकारेण स्वविषयं जानन्ति, स्वविषयम् उद्घाटयन्ति, तर्हि भारतीय शिक्षा ज्ञान परंपरायां ये पुरातनाः विद्याः सन्ति, ते सर्वे नवीन रूपेण एकं स्थानं प्राप्नुवन्ति। सर्वेभ्यो नमः। मया प्रतीयते यत् यद् आवश्यकम् अस्ति तद् अहम् उक्तवान् अस्मि। सर्वे इतोपि उक्तवन्तः सन्ति, सर्वे जानन्ति यत् संस्कृतभाषायाः किं किं कार्यम् इदानीम् अस्ति। नमो नमः। धन्यवादाः अस्माकं गुरुचरणाः। अस्माकं संस्कृतछात्राणां तथा च शिक्षकाणां संस्कृतभाषायाः प्रचारप्रसारे योगदानं किं भवेत्, कः योगदानः भवितव्यः इत्यस्मिन् विषये महोदयेन मूलरूपेण संक्षेपेण प्रकाशितं। धन्यवादं व्याहरामि।
अग्रे गौरव जी, अस्माकं अहं पश्यामि गुरुमहोदयाः मन्ये बहिः सन्ति, तथापि अतिव्यस्ततमं समयं निष्कास्य एते अत्र समागतवन्तः। हरि ओम्। हाँ, हरि ओम्। न श्रूयते किं महोदय? हाँ, नहीं श्रूयते। ओ, अत्र मम ध्वनिः आयाति गौरव जी? आम् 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 आगच्छति। हाँ, अत्र तत्र ये सुबोध तत्र गुरुवर्याः सन्ति ते बहिः सन्ति, हजारीबागे न सन्ति, तथापि व्यस्ततमे समये अत्र आगतवन्तः। अत एव पुनः एकवारं तेभ्यो सादरम् अभिनन्दनं प्रणामाञ्जलिं च विदधामि। जी गुरुजी अग्रे। धन्यवादाः। अत्र समुपस्थिताः सन्ति अस्माकं ज्येष्ठ भ्रातृवर्याः विशिष्टप्रशिक्षकाः डॉक्टर मनीषचन्द्र पाण्डेय महाभागाः। महोदयान् अहं निवेदयामि यत् स्व आशीर्वचांसि वदन्तु, अस्मभ्यं यच्छन्तु। सर्वेभ्यो नमो नमः। सर्वान् प्रणतिं निवेदयामि। अहं तु इदानीमेव सम्प्राप्तोऽस्मि, एकस्मिन् कार्ये अहं संलग्नः अस्मि। अस्तु, तथापि यथा आदेशः अस्ति, वस्तुतः अयं कार्यक्रमः संस्कृतसम्भाषणस्य संस्कृतभारत्याम् आयोजितः वर्तते। अस्मिन् कार्यक्रमे ये समागताः गुरुमहोदयाः सन्ति मुख्यातिथिरूपेण, तान् अहं प्रणतिं निवेदयामि। अत्र ये मम ज्येष्ठाः सन्ति तान् प्रति अपि अहं प्रणतिं निवेदयामि, तथा च अन्ये ये छात्राः सन्ति तेषां स्वागतं करोमि। वस्तुतः अयं कार्यक्रमः बहु समीचीनः अस्ति। कथम् अत्र छात्राः संस्कृतस्य क ख ग इति जानन्तु, संस्कृते कथं तेषां रुचिः भवतु, एतस्य विषये अत्र मम मित्रं रामसेवक महोदयः वर्तते, तथा च मम अनुजः गौरव महोदयाः सन्ति, संदीप महोदयाः सन्ति। इमे सर्वे मिलित्वा सर्वान् छात्रान् प्रति बहु परिश्रमेण संस्कृतं तेषु छात्रेषु तेषां छात्राणां मुखेषु आगच्छेत् इति कृते बहु प्रयासरतः भवन्तः सन्ति। निश्चितम् अयं कार्यक्रमः, अस्य कार्यक्रमस्य यत् उद्देश्यम् आसीत्, यत् उद्देश्यम् अस्ति, तत् सफलतां प्राप्नोति इति अहं मन्ये। तथा च एवमेव अयं कार्यक्रमः अग्रेपि भवेयुः, अयं कार्यक्रमः अग्रेपि भवेत्, छात्राः अधिकाधिकम् अत्र आगच्छेयुः इति मम कामनापि वर्तते। यतोहि संस्कृतं न केवलं सम्भाषणे एव भवेत्, अपि तु आचरणे अपि आगच्छेत् इति अस्माकं लक्ष्यं वर्तते। पूर्वं ये छात्राः अत्र समागताः सन्ति ते संस्कृतं प्रति किञ्चित् जानन्ति, परन्तु मम विश्वासः वर्तते अद्य सम्पूर्णे सत्रे समागत्य तेषां छात्राणां मनसि अयं विश्वासः सञ्जातः यत् ते सर्वे छात्राः संस्कृतं ज्ञातुं
संस्कृतं वक्तुं संस्कृतं लिखितुं सिद्धाः भवन्ति, सिद्धाः सन्ति इति मम दृढीयान् विश्वासः वर्तते। यत्र कुत्रचित् यदि तेषां मनसि शङ्का अस्ति तस्यापि समाधानम् अत्रत्यैः स्थितैः अध्यापकैः प्रशिक्षकैः तस्यापि समाधानं करिष्यते। तो ये छात्राः सन्ति ते प्रतिदिनं यदा कदा सर्वदा यथा कश्चन सहपाठी वर्तते न वा वर्तते तो संस्कृतं नीत्वा एव वदतु, तदा संस्कृतम् आगमिष्यति। संस्कृतं मुखे आगमिष्यति। यदा मुखे आगमिष्यति तदा मनसि एकः विश्वासः जागर्ति। यदा विश्वासः भवति तो सफलता निश्चितं स्वस्मिन् पार्श्वे भविष्यति वा। अस्तु, इमानि वचांसि उक्त्वा अहं विरमामि। धन्यवाद महोदयः। एतस्मिन् कार्यक्रमे मां श्रोतुं सर्वेभ्यः प्रशिक्षकवर्गेभ्यः भूयांसः धन्यवादं ज्ञापयामि। प्रणमामि च। धन्यवादाः महोदयाः, भवन्तः अत्र आगतवन्तः इति अस्माकं कृते सौभाग्यस्य विषयः अयम् अस्ति। एतस्मात् अनन्तरम् अहं रामसेवकमहोदयं विनिवेदयामि यत् स्व आशीर्वचोभिः अत्र समुपस्थितानां छात्राणाम् अतिथीनां च धन्यवादः भवद्भिः विधीयताम्। रामसेवकमहोदय। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीरामदूतं शरणं प्रपद्ये। मान्याः, अद्य 15 दिनात्मकस्य संस्कृतसम्भाषणशिबिरस्य तथा वर्षपर्यन्तं प्रवर्तमानायाः मम संस्कृतकक्षायाः नियमितरूपेण अत्र सहभागित्वाय भवद्भ्यः सर्वेभ्यः छात्रेभ्यः हार्दिकाः तत्र धन्यवादाः। अत्र अस्मिन् कार्यक्रमे संस्कृतसम्भाषणशिबिरस्य समापनसमारोहे उपस्थिताः मुख्यातिथिरूपेण डॉक्टर सुबोध कुमार साहू महोदयाः, अत्र मम अग्रजाः डॉक्टर अवधेश कुमार शर्मा महोदयाः, मम मित्रं मनीष चंद्र पांडे महोदयाः, उपस्थिताः विशिष्ट प्रशिक्षकरूपेण उपस्थिताः अत्र संदीप महोदयाः, प्रवीण महोदयाः एवं मंच संचालकरूपेण तथा प्रशिक्षकरूपेण अत्र येषां प्रतिदिनम् उपस्थितिः आसीत् 15 दिनं यावत् येषां प्रतिदिनम् उपस्थितिः आसीत् ते अत्र गौरव महोदयाः। यतोहि गौरव महोदयं विना
अस्य कार्यक्रमस्य तत्र संभावना न आसीत्। गौरव महोदयेन विना असमर्थता आसीत्, यतोहि मनीष महोदयः अन्यत्र कुत्र व्यस्ताः आसन्। मनीष महोदयः मम दक्षिणहस्तः, गौरव महोदयः अपि दक्षिणहस्तः, वामहस्तः नास्ति कोऽपि। तथापि यदि एकः हस्तः कुत्र गतः, अन्यः दक्षिणहस्तरूपेण गौरव महोदयः आसन्। कार्यक्रमः तु बहु सम्यक् आसीत्। नाम संस्कृतशिक्षणं यद् आसीत्, 5-10 दिवसात्मकं संस्कृतशिबिरं यद् आसीत्, मन्ये एकहोरात्मकः एव आसीत्। तथापि संस्कृतसम्भाषण शिबिरं भवति 10 दिवसात्मकं। संस्कृतभारत्याः 10 दिवसात्मकं संस्कृतसम्भाषणशिबिरं भवति। तत्र पाठ्यबिन्दवः भवन्ति। तेषु दिवसद्वयस्य एव अस्माभिः पठितं। दिवसद्वयस्य एव 8 दिनानि तत्र अवशिष्टानि सन्ति। पश्यन्तु, 5-10 दिनाभ्यन्तरे यदि 2 दिवसात्मकस्य पाठं वयं पठितवन्तः, तर्हि इतोपि 8 दिनानि अवशिष्टानि सन्ति। तेषां पठनं पाठनं वा कदा करिष्यामः इति विषये अपि मम मनसि वर्तते। ग्रीष्मावकाशानन्तरं यानि दिनानि अवशिष्टानि, तेषां कक्षा पुनः भविष्यति। ग्रीष्मावकाशानन्तरं पुनः संस्कृतसम्भाषणकक्षा भविष्यति। अस्मिन् शिबिरे मन्ये मया बहुवारं तत्र कस्यचित् एवं भवति यद् कटुवचनानि उक्तानि, बहुवारम् एवं भवति, ऐसे नहीं ऐसे पढ़ो, ऐसे नहीं ऐसे, शुद्धं वदति अशुद्धं वदति, एवं बहुवारं मया तत्र उक्तानि। अथवा कस्यचित् हृदयम् अपि दुःखितं स्यात् यदि मया। तत्सदृशं मया किमपि इतस्ततः अनर्गलं यदि ब्रूतं स्यात्, तस्य कृते अपि क्षन्तव्योऽयं जनः। सर्वे तत्र अन्यथा मा गृह्णन्तु। भवन्तः तत्र छात्राः, सम्पूर्णं जीवनं तत्र अवशिष्टं वर्तते। लाभालाभौ जयाजयौ एवं वर्तते। यशः अपयशः, कुत्र यशः मिलति कुत्र अपयशः मिलति, कुत्र लाभः कुत्र अलाभः, कुत्र जयः कुत्र पराजयः, एवं सर्वं जीवने भवन्तः तत्र प्राप्स्यन्ति। तथापि ये खलु छात्राः सन्ति, बहु तत्र विद्वांसाः सन्ति। एकवारं वदामि, अनन्तरं ते शुद्धं वदन्ति, शुद्धं गायन्ति। कियान् तत्र मनोरमं गीतं गायन्ति। स्वरः, कियत् स्वरः वर्तते भवतां समेषां, बहु सुन्दरः स्वरः। सुन्दररीत्या पठन्ति, गायन्ति, वदन्ति, भाषणं कुर्वन्ति। सर्वं संस्कृतभाषया भवन्तः कर्तुं शक्नुवन्ति। मम अद्य किञ्चित् दुःखम् अपि अनुभवामि। भवन्तः तत्र
कदा मिलिष्यन्ति इति अहं न जानामि, एकमासाभ्यन्तरे 2 मासाभ्यन्तरे, किन्तु यावत् पर्यन्तं भवन्तः अत्र आसन् गीतं श्रुत्वा मम मनसि तत्र प्रमोदः जायते। वारं वारम् अहर्निशं भवतां समेषां वचांसि श्रुत्वा बहु मम मनः गदगदायते। तर्हि एवमेव भवतु, अग्रे अपि कक्षा भविष्यति इति अहं वचनं ददामि। ये खलु अत्र छात्राः सन्ति, समयं निष्कास्य अहमपि सम्यक्तया संस्कृतं वक्तुं न शक्नोमि। भवन्तः जानन्ति अपि, धाराप्रवाहरूपेण साम्प्रतं यावत् अपि न शक्नोमि अहं धाराप्रवाहरूपेण। तर्हि धाराप्रवाहिता कथम् आगमिष्यति? निरंतर अभ्यासेन। ममापि यदा अभ्यासः न भवति तदा एवमेव स्थितिः भवति, डगमगायते सर्वं। यदा अभ्यासः भविष्यति तदा सर्वं सम्यक् भविष्यति। तर्हि अवधेश सर्वमहोदयः पुनः एकवारम्, अवधेश महोदयः अपि प्रतिदिनं समयं निष्कास्य अत्र आगतवन्तः। ये खलु अत्र छात्राः सन्ति तेभ्यः सर्वेभ्यः पुनः एकवारं धन्यवादं प्रददामि। एवं गौरव महोदयः तु सन्ति एव, अग्रे अपि संस्कृत संभाषण शिबिरं सञ्चालयामः। गौरवजी। आं निश्चयेन महोदय। हाँ, अस्ति एव। अहं चिन्तयामि संस्कृत भारत्याः प्रति निस्वार्थरूपेण भवतां सेवा दृश्यते। गौरव महोदयस्य निस्वार्थरूपेण अहर्निशरूपेण गौरव महोदयः तत्र समर्पितः अस्ति। एवं निश्चयेन अहम् अनुभवामि, चिन्तयामि। एकं वाक्यं वर्तते, मील का पत्थर। तर्हि मीलस्तंभः, ये मील का पत्थर आप साबित कर रहे हैं गौरव जी। निश्चित ही ये आपके लिए बहुत ही, आपके भविष्य, उज्जवल भविष्य के लिए ये लाभकारी होगा। निश्चय ही आपका मंगल हो और आपके उज्जवल भविष्य की हार्दिक शुभकामनाएं। ऐसे ही आप पठन पाठन कराते रहिए, हम लोगों के साथ जुड़े रहिए, जोड़े रहिए, और हम सभी मिलके सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःख भाग् भवेत्, मा कश्चित् दुःख भाग् भवेत्। एवं उक्त्वा अहं मम वाणीम् अत्र विरमामि। नमो नमः। धन्यवादाः महोदयः। वस्तुतः अहमपि एकः छात्रः एव अस्मि। यस्मात् कारणात् मम मुखे संस्कृतम् अस्ति। ते अस्माकं गुरुचरणाः अत्र साक्षात् विराजन्ते, अस्माकं संस्कृतविभागस्य विभागाध्यक्षाः। यस्मात् कारणात् मम मुखे संस्कृतमस्ति, अहं संस्कृतभारत्याम् अस्मि। महोदयेन एव कृपाप्रसादेन अस्मि यदस्मि। यतोहि महोदयानाम् अहं कृपापात्रः शिष्यः अस्मि इति अस्माकं मदीयः सौभाग्यः अयं वर्तते यदहम् अस्मि। अन्यथा मम किमपि योगदानम् अस्मिन् संस्कृतभारत्यां भवतु अथवा संस्कृतक्षेत्रे न भवितुं शक्नोति। यथा गुरोः कृपा यदि अस्मासु नास्ति तर्हि छात्रस्य किमपि वैशिष्ट्यमेव नास्ति इति अहं मन्ये। अतः एकवारं महोदयं प्रणामान् विनिवेदयामि, तथा च सर्वान्
छात्राणपि अहम् एकमेव वाक्यं वदामि यत् सर्वे मम बान्धवाः सन्ति। ग्रीष्माकाशे ग्रीष्माकाशाभ्यन्तरे तु कक्षा न भविष्यति। तर्हि वयं किं कुर्मः? वयं प्रतिदिनं कमपि कांश्चिदपि दूरवाणीं कर्तुं शक्नुमः। महोदय कुत्र अस्ति, कथमस्ति, किं कार्यं करोति, 5 निमेषः एव सर्वेषां पार्श्वे भवन्तः सर्वे भवत्यश्च दूरवाणीं कुर्वन्तु। यतोहि अभ्यासः अपेक्षितः। अस्यां भाषायां यदि अधिकारः अस्माभिः अपेक्षितः, अधिकारः अपेक्षितः, तर्हि अभ्यासः अपेक्षितः। अभ्यासः कथं भविष्यति? अभ्यासः एतदर्थमेव अहं वदामि यत् प्रतिदिनम् एकमेव जनं दूरवाणीं कुर्वन्तु सर्वे। मामपि कर्तुं शक्नुवन्ति, प्रतिदिनं न। अद्य मां कुर्वन्तु, श्वः अन्यं कुर्वन्तु, श्वः अन्यं कुर्वन्तु, 5 निमेषस्य कृते एव कुर्वन्तु। एतेन माध्यमेन एव अस्माकं भाषायाम् अधिकारः भविष्यति। वयं संस्कृतं सम्यक् रूपेण वक्तुं समर्थाः भविता स्मः इति मम चिन्तनमस्ति। एवमेव उक्त्वा अहं विरमामि। सर्वे धन्यवादार्हाः सन्ति। अन्ते अहम् अत्र अस्य कार्यक्रमस्य समापनं कर्तुं शान्तिमन्त्रेण अस्य समापनं कर्तुं पीयूषम् आह्वयामि। पीयूष। आं महोदय। ॐ सर्वेषां स्वस्तिर्भवतु, सर्वेषां शान्तिर्भवतु, सर्वेषां पूर्णं भवतु, सर्वेषां मङ्गलं भवतु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अस्तु, तर्हि किं विरमामः गुरुजी? आं महोदय, समयः अपि बहु अधिकः जातः। समयः तु